आचारं ब्रह्महत्या विपोवते आकाशापतितं तोयं यत्तु सागरं सर्वदेव नमस्कारं केशवान् प्रतिगच्छति टेबल आराम से नक्षत्रमय जन्तदेवास्तानि धर्माणि प्रथमान्यासन्नाः तीरनाकं नैवानः शतं तयत्र भूरि साध्याः भवन्ति देवाः ॐ राजाधिराजाय प्रसह्यसायिने नमो वयं विष्णुराय कुर्महे सविकामाय कामकामाय मह्यं कवितरुवे ददातु कुबेराय वैष्णवाय महाराजाय वे नमः ॐ विश्वतश्रुतविश्वधोमुखं विश्वतो बाहुरुतविश्वधमुखात् ब्रह्मोऽप्यां धमति सम्पदत्ते ध्यावा भोगे जलयं तदेव एकः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ॐ कात्यायने च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गे प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो प्रचोदयात् ॐ महालक्ष्मी च विद्महे सर्वशक्ति च धीमहि तन्नो देवी प्रचोदयात् ॐ नकुलनागाय विद्महे विद्वन्ताय धीमहि तन्नो सर्पः प्रचोदयात् ॐ भागीरथी च विद्महे विष्णुपदवे च धीमहि तन्नो